अथ चत्वारिंशः सर्गः। श्रुत्वा तु वचनम् तस्य वायसूनोर्महात्मनः उवाचात्महितम् वाक्यम् सीतासुरसुतोपमा। त्वाम् दृष्ट्वा प्रियवक्तारम् सम्प्रहृष्यामि वानर, अर्धसञ्जातसस्येव वृष्टिम् प्राप्य वसुन्धरा। यथा तम् पुरुषव्याघ्रम् गात्रैः शोकाभिकर्षितैः संस्पृशेयम् स कामाहम् तथा कुरु दयाम् मयि। अभिज्ञानम् च रामस्य दद्या हरिगणोत्तमा, क्षिप्तामिषीकाम् काकस्य कोपादेकाक्षिशातनीम्। मनःशिलायास्तिलको गण्डपार्श्वे निवेशितः, त्वया प्रणष्टे तिलके तम् किल स्मर्तुमर्हसि। सवीर्यवान् कथम् सीताम् हृताम् समनुमन्यसे, वसन्तीम् रक्षसाम् मध्ये महेन्द्रवरुणोपमा। एष चूडामणिर्दिव्यो मया सुपरिरक्षितः, एतम् दृष्ट्वा प्रहृष्यामि व्यसने त्वामि वानघ। एष निर्यातितः श्रीमान् मया ते वारिसम्भवः, अतः परम् न शक्ष्यामि जीवितुम् शोकलालसा। असह्यानि च दुःखानि वाचश्च हृदयच्छिदः, राक्षसैः सह संवासम् त्वत्कृते मर्षयाम्यहम्। धारयिष्यामि मासम् तु जीवितम् शत्रुसूदना, मासादूर्ध्वम् न जीविष्ये त्वया हीना नृपात्मजा। घोरो राक्षसराजोऽयम् दृष्टिश्च न सुखामयी, त्वाम् च श्रुत्वा विषज्जन्तम् न जीवेयमपि क्षणम्। वैदेह्यावचनम् श्रुत्वा करुणम् साश्रुभाषितम्, अथाब्रवीन्महातेजा हनूमान्मारुतात्मजः। त्वच्छोकविमुखो रामो देवि सत्येन ते शपे, रामे शोकाभिभूते तु लक्ष्मणः परितप्यते। दृष्ट्वा कथञ्चिद्भवति न कालः परिदेवितुम्, इमम् मुहूर्तम् दुःखानामन्तम् द्रक्ष्यसि भामिनी। ताबुभौ पुरुषव्याघ्रौ राजपुत्रावनिन्दितौ, त्वद्दर्शनकृतोत्साहौ लङ्काम् भस्मीकरिष्यतः। हत्वा तु समरे रक्षो रावणम् सह बान्धवैः, राघवौ त्वाम् विशालाक्षि स्वाम् पुरीम् प्रतिनेष्यतः। यत्तु रामो विजानीयादभिज्ञानमनिन्दिते, प्रीतिसञ्जननम् भूयस्तस्य त्वम् दातुमर्हसि। साब्रवीद्दत्तमेवाहो मयाभिज्ञानमुत्तमम्। एतदेव हि रामस्य दृष्ट्वा यत्नेन भूषणम्, श्रद्धेयम् हनुमन् वाक्यम् तव वीर भविष्यति। सतम् मणिवरम् गृह्य श्रीमान् प्रवगसत्तमः, प्रणम्य शिरसा देवीम् गमनायोपचक्रमे। तमुत्पातकृतोत्साहमवेक्ष्य हरियूथपम्। वर्धमानम् महावेगमुवाच जनकात्मजा, अश्रुपूर्णमुखी दीना बाष्पगद्गदया गिरा। हनूमन् सिंहसङ्काशौ भ्रातरौ रामलक्ष्मणौ, सुग्रीवम् च सहामात्यम् सर्वान् ब्रूया अनामयम्। यथा च स महाबाहुर्माम् तारयति राघवः, अस्माद्दुःखाम्बुसंरोधात् त्वम् समाधातुमर्हसि। इदम् च तीव्रम् मम शोकवेगम् रक्षोभिरेभिः परिभत्सनम् च। ब्रूयास्तु रामस्य गतः समीपम् शिवश्च ते ध्वास्तु हरिप्रवीरा। स राजपुत्र्या प्रतिवेदितार्थः कपिः कृतार्थः परिहृष्टचेताः, तदल्पशेषम् प्रसमीक्ष्य कार्यम् दिशम् ह्युदीचीम् मनसा जगाम। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे चत्वारिंशः सर्गः।